शरणं प्रपद्ये। श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयदया स्फुरन्त्या। नित्याश्रिताय निरवत्य गुणाय तुभ्यं स्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रीशश्रिया घटिकया त्वदुपाय भावे प्राप्ये त्वयि स्वयमुपेयदया स्फुरन्त्या। नित्याश्रिताय निरवत्य गुणाय तुभ्यं स्यां किङ्करो वृषगिरीश न जातु मह्यम्। श्रियः कान्ताय कल्याणनिधये निधयेऽर्तिनाम्। श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रियः कान्ताय कल्याणनिधये निधयेऽर्तिनाम्। श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी स विभ्रमालोकः शुभ्रो विभ्रमचक्षुषे